कस्मैचिद्विश्वतस्त्विषे अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहं। नमः सभायै। मया इदानीं न्यायशास्त्रोक्तदिशा विशेषपदार्थस्य विषये यथामति किञ्चित् प्रस्तूयते। सामान्याश्रये क्वचिद्व्यक्तौ विद्यमानः क्वचिच्च अविद्यमानः धर्मः विशेषः। सोऽयं विशेषः द्विविधः, यथा एकमात्रवृत्तिः अनेकवृत्तिश्चेति। आद्यो यथा द्रव्यत्वसामान्यवती आकाशे एव विद्यमानः आकाशत्वं, काले एव विद्यमानः कालत्वं, प्रत्येकपरमाणुमात्रगतं तद्व्यक्तित्वम् इति। द्वितीयो यथा द्रव्यत्वसामान्यवत्सु पिकशुकादिषु वर्तमानम् अजगदादिषु अविद्यमानं पक्षित्वं, वृक्षत्वसामान्यवत्सु सर्वेषु वटेषु विद्यमानं पलाशादिषु अविद्यमानं वटत्वं, गुणत्वसामान्यवत्सु शुक्लनीलादिरूपेषु विद्यमानं रसगन्धादिषु अविद्यमानं रूपत्वम् इति। अनेकवृत्तिविशेषः द्विविधः, समान असमानकालिक अनेकवृत्तिः, असमानकालिक अनेकमात्रवृत्तिः इति। आद्यः यथा समानकाले विभिन्नकाले च विद्यमानासु अनेकगोव्यक्तिषु समवेतं गोत्वम् एवं मनुष्यत्वादिः। द्वितीयः यथा चैत्रस्य बाल्यादारभ्य वार्धक्यं यावत् अनन्तानि असमानकालिकानि यावन्ति शरीराणि भवन्ति तावत्सु शरीरेषु समवेतं चैत्रत्वम् एवं मैत्रत्वादिः। अनेकमात्रवृत्तिविशेषः सामान्यमपि भवति। तद्यथा पृथिवीत्वं द्रव्यत्वापेक्षया विशेषधर्मः, बीजत्ववृक्षत्वाद्यपेक्षया सामान्यम्, एवं पक्षित्वं जीवित्वापेक्षया विशेषः, पिकत्वशुकत्वाद्यपेक्षया सामान्यं, रूपत्वं गुणत्वापेक्षया विशेषः, शुक्लत्वनीलत्वाद्यपेक्षया सामान्यम् इति। एकमात्रवृत्तिविशेषस्तु सामान्यं न भवति। सोऽयम् एकमात्रवृत्तिविशेषः नित्यद्रव्येषु परमाणुषु गगनादिषु च भवति, न जन्यद्रव्येषु। यथा गवादिषु पशुषु अश्वादिभ्यः पश्वन्तरेभ्यः व्यावृत्तत्वप्रतीतिः जातिगुणक्रिया अवयवनिमित्तवशात् भवति। गौः कपिलः मन्दगतिः पीनकुद्मान् इति। एवम् अवयवानां पुनः तदवयवनिमित्तवशात् इतरव्यावृत्तत्वं सिद्ध्यति। एवं क्रमेण द्विणुकपर्यन्तानां जन्यद्रव्याणाम् इतरव्यावृत्तत्वं सिद्ध्यति। अतिरिक्तविशेषमन्तर इव सिद्ध्यति। तुल्यक्रियागुणजातिमत्सु निरवयवेषु परमाणुप्रभृतिषु नित्यद्रव्येषु च इतरभेदसाधकानां निमित्तानां गुणक्रियाजातीनाम् अवयवानां च विरहात् इतरव्यावर्तकतया अतिरिक्तविशेषः सिद्ध्यति इत्युक्त्वा विरमामि। ओम शं। गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरुरेव जगत्सर्वं तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। ओम सत्यज्ञानसुखस्वरूपमूलं क्षीराब्धिमध्ये स्थितं योगारूढमतिप्रसन्नवदनं भूषा सहस्रोज्ज्वलं त्र्यक्षं चक्रपिनाकसाभयवरान् दुर्गाणमर्कच्छविं छत्रीभूतफणीन्द्रविन्दुतं लक्ष्मीनृसिंहं वदे। ध्यायामि नारसिंहाख्यं ब्रह्मवेदान्तगोचरं भवाद्विरणोपायं योगानन्दं जगद्गुरुम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं धीनं भद्रं मृत्युमृत्युं नमाम्यहम्। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुस्त्वमेव सर्वं मम देवदेव। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सन्तु जीवन्तु शरदां शदाम्। ओम स्वस्ति।
విఘ్నద్వాంత నివారణైకధరణి విఘ్నాడవీ హవ్యవాడు విఘ్నవ్యవాడు పునోదమద్దగరుడు విఘ్నవ్యాళకులు ప్రమద్దగరుడు విఘ్నేన పంచానన విఘ్నాఘోజగణ ప్రచండమాను విఘ్నేశ్వర పాతుమా శ్రీ విఘ్నేశ్వర పాతుమా పరమ ఋషి మండలుడు మధ్యదే పరమ ఋషి మండలుడు మధ్యదే మరవైశ్వరుడు యజ్ఞేశ్వరుల ప్రవయలు వరజటా మండలుని సేవివే పరికిసుత అభినమిసి భీష్మను చరణ ప్రక్షాళన భేద పరికిసుతాభినమిసి భీష్మను చరణ ప్రక్షాళన భేద శివని దీర్ఘవరిషి మధుపర్గారిహలో గురు బ్రహ్మ గురు విష్ణు గురుదేవ మహేశ్వర గురు పరబ్రహ్మ తస్మై శ్రీ గురవే నమః తస్మై శ్రీ గురవే నమః తస్మై శ్రీ గురవే నమః గురువే నమో నమః సుగ్రీవమిత్రం పరమం పవిత్రం సీతాకళత్రం నవమేఘగాత్రం కారుణ్యపాత్రం శతపత్రనేత్రం శ్రీరామచంద్రం సతతం నమామి సంసారసారం నిగమప్రచారం ధర్మావతారం హతభూమిభారం సదా నిర్వికారం సుఖసింధుసారం శ్రీరామచంద్రం సతతం నమామి లక్ష్మీవిలాసం జగదానివాసం భూదేవవాసం శరదిందుహాసం లంకావినాశం భువనప్రకాశం శ్రీరామచంద్రం సతతం నమామి మందారమాలం వచనే రసాలం గుణైర్విశాలం హతసప్తతాళం ద్రవ్యాదపాలం సురలోకపాలం శ్రీరామచంద్రం సతతం నమామి వేదాంతమానం సకలై సమానం ధృతారిమానం త్రిదశ ప్రధానం గజేంద్రయానం విగతావసానం శ్రీరామచంద్రం సతతం నమామి శ్యామాభిరామం నయనాభిరామం గుణాభిరామం వచనాభిరామం
सततं नमामि श्रीरामचन्द्रं सततं नमामि। श्रीरामचन्द्राष्टकं सम्पूर्णम्।